श्री गुरुभ्यो नमः हरिः ओ विघ्नेश्वरपूजा शुक्लाम्बरदरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्न उपशान्तये प्राणायम्य मोपात्त समस्त दुरिदक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् करिष्यमाणस्य कर्मणः निर्विघ्नेण परिसमाप्त्यर्थम् आदौ महागणपतिपूजाम् करिष्ये वन्दे महागणपतिम् मदनारिसूनुम् मोरुसंस्तवणिदाभुजवेष्टिदाङ्गम् वल्लीशपूर्वजमहेष्टतराश्रितानाम् वाणीपति प्रमुखदेवगणाचिदाङ्घ्रिम् अस्मिन् हरिद्राबिम्बे सुमुखम् विघ्नेश्वरम् ध्यायामि आवाहयामि विघ्नेश्वराय नमः आसनम् समर्पयामि विघ्नेश्वराय नमः पादयोः पाद्यम् समर्पयामि विघ्नेश्वराय नमः हस्तयोः अद्यम् समर्पयामि विघ्नेश्वराय नमः मुखे आचमनीयम् समर्पयामि विघ्नेश्वराय नमः स्नानम् समर्पयामि विघ्नेश्वराय नमः स्नानानन्तरम् आचमनीयम् समर्पयामि विघ्नेश्वराय नमः वस्त्रार्थम् अक्षतान् समर्पयामि विघ्नेश्वराय नमः गन्धान् धारयामि विघ्नेश्वराय नमः हरिद्राकुङ्कुमम् समर्पयामि विघ्नेश्वराय नमः पुष्पमालाम् समर्पयामि विघ्नेश्वराय नमः पुष्पैः पूजयामि वोम सुमुखा यन्मा हम वोम येकदंता यन्मा हम वोम कपिला यन्मा हम वोम गजकर्णका यन्मा हम वोम लंबोधरा यन्मा हम वोम विकटा यन्मा हम वोम विघ्नराजा नमः ॐ गणाध्यक्षाय नमः ॐ फालचन्द्राय नमः ॐ गजाननाय नमः ॐ नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ओम् हरिद्रागणपतये नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि विघ्नेश्वराय नमः धूवमाघ्रापयामि विघ्नेश्वराय नमः दीपम् दर्शयामि विघ्नेश्वराय नमः नैवेद्यम् निवेदयामि विघ्नेश्वराय नमः निवेदनानन्तरम् आचमनीयम् समर्पयामि नमः ताम्बूलम् समर्पयामि विघ्नेश्वराय नमः कर्पूरनीराजनम् समर्पयामि विघ्नेश्वराय नमः मन्त्रपुष्पम् समर्पयामि विघ्नेश्वराय नमः स्वर्णपुष्पम् समर्पयामि वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा विघ्नेश्वराय नमः प्रार्थनापुष्पाञ्जलिम् समर्पयामि शुक्लाम् शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्याये सर्वविघ्न उपशान्तये यम्य ममोवार्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् शुभे शोभने मुहूर्ते आद्यब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे वरदःखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादी षष्टिसंवत्सराणाम् मध्ये